मुदा करतमोदकं सदा विमुक्तिसाधकं कलाधरावतंसकं विलासिलोकरक्षकं मुदा करतमोदकं सदा विमुक्तिसाधकं कलाधरावतंसकं विलासिलोकरक्षकम् अनायकैकनायकं विनाशिते बदैत्यतं नताशवाशुनाशकं नमामि तं विनायकम्। अनायकैकनायकं विनाशिते बदैत्यतं नताशुभाशुनाशकं नमामि तं विनायकम्। नमामि तं विनायकम्। न तेतराधिभीकरं नवोदितासभास्वरं न मत्सुरारिनिर्जरं न ताधिकापदुर्धरं सुरेश्वरं निधीश्वरं गजेश्वरं गणेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरं परात्परं निरन्तरम्। समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं धरेतरोदरं वरं वरे भवत्रमक्षरं कृपाकरं क्षमाकरं मुदाकरं यशस्करं मानस्करं नमस्कृतं नमस्करोमि भास्वरम् नमस्करोमि भास्वरम्। अकिञ्चनार्थिमार्जनं चिरन्तनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणं प्रपञ्चनाशभीषणं धनञ्जयादिभूषणं तपोलदानवारणं भजे पुराणवारणम् भजे पुराणवारणम्। हितान्तकान्तदन्तकान्तिमन्दकान्तकात्मजम् अचिन्त्यरूपमन्त्रहीनमन्तराय गृन्तरं हृतन्तरे निरन्तरं वसन्तमेव योगिनं त्वमेकदन्तमेव तं विचिन्तयामि सन्ततं हृतन्तरे निरन्तरं वसन्तमेव योगिनं त्वमेकदन्तमेव तं विचिन्तयामि सन्ततं। महागणेश पञ्चरत्नमाधरेण योन्वहं प्रगल्पति प्रभातके हृदि स्मरन् गणेश्वरम् अरोगतामदोषतां सुसाहितिं सुपुत्रतां समाहितायुरष्टभूतिमभ्युपैति सोचिरात् समाहितायुरष्टभूतिमभ्युपैति सोचिरात्। मुदा करतमोदकं सदा विमुक्तिसाधकं कलाधरावतंसकं विलासिलोकरक्षकं मुदा करतमोदकं सदा विमुक्तिसाधकं कलाधरावतंसकं विलासिलोकरक्षकम् अनायकैकनायकं विनाशिते बदैत्यतं नताशवाशुनाशकं नमामि तं विनायकम्। अनायकैकनायकं विनाशिते बदैत्यतं नताशुभाशुनाशकं नमामि तं विनायकम् नमामि तं विनायकम्। न तेतराधिभीकरं नवोदितासभास्वरं न मत्सुरारिनिर्जरं नताधिकापदुर्धरं सुरेश्वरं निधीश्वरं गजेश्वरं गणेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरं, परात्परं निरन्तरम्। समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं धरेतरोदरं वरं वरे भवत्रमक्षरं कृपाकरं क्षमाकरं मुदाकरं यशस्करं मानस्करं नमस्कृतं नमस्करोमि भास्वरम्, नमस्करोमि भास्वरम्। अकिञ्चनार्थिमार्जनं चिरन्तनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणं प्रपञ्चनाशभीषणं धनञ्जयादिभूषणं तपोलदानवारणं भजे पुराणवारणं, भजे पुराणवारणम्। हितान्तकान्तदन्तकान्तिमन्दकान्तकात्मजम् अचिन्त्यरूपमन्त्रहीनमन्तराय गृन्तरं हृदन्तरे निरन्तरं वसन्तमेव योगिनं त्वमेकदन्तमेव तं विचिन्तयामि सन्ततं हृदन्तरे निरन्तरं वसन्तमेव योगिनं त्वमेकदन्तमेव तं विचिन्तयामि सन्ततं। महागणेश पञ्चरत्नमाधरेण योन्वहं प्रकल्पति प्रभातके हृदि स्मरन् गणेश्वरम् अरोगतामदोषतां सुसाहितिं सुपुत्रतां समाहितायुरष्टभूतिमभ्युपैति सोचिरात्, समाहितायुरष्टभूतिमभ्युपैति सोचिरात्।